सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं। वन्दे संस्कृतमातरम्। सुप्रभातः। एकनिमिषम्। नमस्ते भगिनि। अस्तु। अद्य वयं स्वरसन्धि मध्ये वृद्धिसन्धिः इति पश्यामः। अस्तु। वृद्धिसन्धिः इत्युक्ते यत्र पूर्वपदस्य अन्तिमाक्षरम् अकारः वा आकारः भवति चेत् अनन्तरं परपदस्य आदि अक्षरम् एकारः, ऐकारः, ओकारः, औकारः एतानि भवन्ति चेत् तयोः स्थाने किं भवति? एकारः वा औकारः आदेशः भवति। Understood? If the first if the last letter of the first word is a or a, anything, okay, and then the next word, the first letter is a, I, o, au, any of these. It can be a, I, o, au, okay, any of these. It will be replaced by what? It will be replaced by I. A plus ai will become I, and a plus o or au will become au. Okay, this is called vriddhi. Vriddhi means something which is increasing, isn't it? Vriddhi. So that is what a becomes vriddhi as I, o becomes a vriddhi au. Okay, we can remember something like that. So here अकारः एकारः योजनेन किं भवति? ऐकारः। समानम् अकार ऐकार योजनेन अपि ऐकारः एव भवति। आकारः एकारः योजनेन ऐकारः भवति। समानम् आकारः ऐकारः योजनेन अपि ऐकारः भवति. So whether it is a or a in the first word, the last letter of the first word, whether it is a or a, and in the second, the if it is a or I, it will become I only. Similarly, akarah, okarah योजनेन किं भवति? औकारः एव भवति. अनन्तरम् अकार औकार योजनेन अपि औकारः भवति. आकारः ओकारः योजनेन औकारः भवति. आकार औकार योजनेन औकारः भवति. अस्तु वा? Now let us see some examples so that you understand this better. So here tatra adhikam eva. So tatra adhikam eva. I'm going to split this words. Okay, so it will become ta adhikam tra adhikam a. Okay, and then eva is a adhikam va. So here akarah is the last sound or the last letter of the first word. Ekarah is the first letter of the second word. Okay, so akara ekara yojanam bhavati. So when they
combine. So what will happen? So it will become aikarah. So akara aikara yojanena, sorry, akara ekara yojanena aikarah bhavati. Okay, so it becomes tatraiva. Okay, who is this? Next, this is clear to all of you? Okay, next. Now here, Raja Adhikam Aishwaryam. So, Raja Adhikam Aishwaryam aham vibhajya likhami. Ra ij a iti अन्तिमाक्षरम् अस्ति. राजा मध्ये आकारः भवति अन्तिमाक्षरम्. ऐश्वर्यम् इति ऐश्वर्यम् इति अहं लिखितवती. सो आ अधिकम् ऐ एव भवति किल. अतः राज ऐश्वर्यम्. सो योजनेन राजैश्वर्यम्. अस्तु. वन अधिकम् ओषधिः. वन अकारः भवति, अनन्तरम् ओकारः भवति. ओषधि मध्ये ओकारः प्रथमाक्षरं भवति. अकार ओकार योजनेन किं भवति? औकारः इति. सो वन औषधिः. अतः वनौषधिः इति. अनन्तरं दिव्य अधिकम् औषधं. दिव्य यकार अकार. सो अन्ते किं भवति? अकारः एव भवति. अनन्तरं परपदस्य आदि अक्षरं किं भवति? प्रथमाक्षरम् औकारः. अतः अकार औकार योजनेन किं भवति? औकारः एव भवति. अतः दिव्य इय औ. सो दिव्यौ. So it becomes divyaushadham. Astu va? Any doubts in this? Is it clear? Samyak. So let's do an exercise on this. Abhyasa kurmah. Tava adhikam aishwaryam. Ka vadati? अहं वदामि. वदतु भगिनी. इच् प्लस् यु प्लस् ए प्लस् श्वर्यम्. ऐ प्लस् श्वर्यम्. तवैश्वर्यम्. बहु सम्यक्. तवैश्वर्यम्. पूर्वपदस्य अन्तिमाक्षरं परपदस्य योजनेन ऐ भवति. अतः तवैश्वर्यं. बहु सम्यक्. गोदै भगिनी वदतु. तथा अधिकम् एव. त अधिकम् अधिकम् आ अधिकम् ए एव. आ अधिकम् ए योजनीय ऐ भवति. अतः तदैव. तथैव. धन्यवादः. तथैव. सो आकारः एकारः योजनेन ऐकारः भवति. अतः तथा अधिकम् एव तथैव. अनन्तरं राष्ट्र अधिकम् ऐक्यम्. का वदति? आं विजयपति वदतु. प्रथमाक्षर राष्ट्र. अन्तिमाक्षरम् आ. द्वितीय अक्षरम् ऐ. आ अधिकम् ऐ
ऐ भवति राष्ट्रैक्य बहु सम्यक् राष्ट्रैक्यम् अकार ऐकारयोजनेन ऐकारः एव भवति अतः राष्ट्रैक्यम् ऐ सम्यक् जन अधिकम् औचित्यम् वदतु मीरा भगिनी जनपदस्य अन्तिम अक्षरम् परपदस्य आदि अक्षरम् औ आ अधिकम् औ अधिकम् औ भवति जनौचित्यम् बहु सम्यक् जनौचित्यम् अकार औकारयोजनेन औकारः एव भवति अतः जनौचित्यं सम्यक् बहु सम्यक् अनन्तरं तस्य अधिकम् ओदनं का वदति उषा भगिनी वदति वा तस्य अधिकम् ओदनं परपदस्य या या आकूटल् आ अधिकं कूटल् ओ कूटल् ये नास्ति भगिनी कूटल् नास्ति अधिकं भवति योजनं वा अधिकं तस्य तस्य पदस्य अन्तिम अक्षरं किं भवति अकारः भवति अकारः योजनेन किं भवति अकार अधिकम् ओ तस्योदनम् ओ न भवति किल अकार ओकार योजनेन किं भवति वृद्धिसन्धि मध्ये औकारः अ प्लस ओ will give you au plus o will give you au only so now what will it become तस्योदनम् o na bhavati kila तस्योदनम् तस्योदनम् अनन्तरं दृष्ट्वा अधिकम् एतत् वदतु अस्तु पद्मा भगिनी दृष्ट्वा पूर्वपदस्य अन्तिम अक्षरम् आ भवति परपदस्य आदि अक्षरं ये भवति सो आ अधिकं ये योजनेन ये ऐ भवति दृष्ट्वैतत् सम्यक् बहु सम्यक् अनन्तरं नव अधिकम् औषध कोदे भगिनी वदतु पूर्वपदस्य अन्तिम अक्षरम् इव अधिकम् अ परपदस्य प्रथमाक्षरम् औ अ प्लस् औ औ एव भवति नवौषध बहु सम्यक् नवौषधं मकारः नास्ति अनन्तरम् अद्य अधिकम् एव वदतु मीरा भगिनी पूर्वपदस्य अन्तिम अक्षरम् आ परपदस्य आदि अक्षरं ये आ अधिकं ये ऐ भवति अदैव अद्यैव अनन्तरम् एकमपि अभ्यासं भवति अत्र गङ्गौघः विभज्य वदतु कोदे भगिनी वदतु अंग प्रथम पूर्वपदस्य अन्तिम अक्षरम् अंग न भवति
कथं वदति भगिनि विभज्य वदतु विभज्य इत्युक्ते यू गङ् गङ् अधिकं गौगद गौगः न मीरा भगिनी गङ्गा आ, गङ्गा ग- अधिकम् ओघः सम्यक् गङ्गा अधिकम् ओघः आ see the words when you अधिकम् ओ split the words it should make some sense also. Okay, if you say ganga then it doesn't make any sense. So ganga, see where the au is coming, so that is our clue. Where is this au coming? Here. Okay, so here au is there, so how do we split the au so that it makes a meaningful word? Either it has to be akarah or akarah. So we can say ganga adhikam oghah or aughah. Doesn't make sense. Ganga, yes, makes sense. Ganga adhikam oghah. Like that. By practice we will learn this much better. Okay va? ஒன்றும் பிரச்சனை இல்லை. நெக்ஸ்ட் சதைவ. ஆம் விஜயா भगिनी वदतु भगिनी. सद् अधिकम् एव दै आ अधिकं ये योजनेन ऐ भवति अस्तु. इसलिए सद् अधिकम् एव सद् न भवति अत्र. सदा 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 अधिकम् एव सदा अधिकम् एव सदैव. ओके नेक्स्ट महौषधिः. का वदति पद्मा भगिनी वा वदतु. महौ प्लस महौषधिः महा महा प्लस ओषधिः सम्यक्. महा प्लस ओषधिः महौषधिः. अकार ओकार योजनेन औकारः भवति, अतः महा ओषधिः. सम्यक्, बहु सम्यक्. अनन्तरं कोदे भगिनी वदतु. बिम्बौष्ठी. बिम्ब प्लस् ओष्टि. बहु सम्यक्. बिम्ब प्रथम पूर्वपदस्य अन्तिमाक्षरम् इब् अधिकम् अ, परपदस्य आदि अक्षरम् ओ मिलित्वा योजयित्वा बिम्बौष्टि भवति. बहु सम्यक्. बिम्बौष्टि. बहु सम्यक्. अनन्तरं परमौदार्यं. का वदति? परमौदार्यम्. अस्तु वदतु विजया भगिनी. परम औदार्यम्. बहु सम्यक्. दट्स् इट्. परम औदार्यम्. अकार औकार योजनेन औकारः एव भवति. Bhagini, I have one doubt, Bhagini. In the book, fourth one is Divya Aushadam, is Divya plus Aushadam. But the next one is Vanaushadhi, but this term changes to O instead of Aushabdam, the Parapadam. That is okay, Bhagini. Both are correct only. Oshadhi or Aushadhi is correct only. Both are correct. Okay. You can use anyone. चैतत्. उषा भगिनी वदतु. एकमपि न वदतु. प्रयत्नं करोतु भगिनी. When you try you will get. चैतत् चैतत् ஐ இருந்தா அந்த இடத்துல தான் we should split. So first letter chai, so it becomes ava bagni. Appa chai kutal atatta, chai adhikam atatta. चै अधिकम् ए वा ऐ वा ऐ भवति किल.
So when you have the last letter of the first word as a or a, and the next letter should be a or chai I, only chai then you will get what? I. So now you try. chai chai adhigam at. Aha. See, chai, if chai is already there, then what is the use of sandhi here? Sandhi will happen when the first letter, when the Is last it letter of, it has to be akarah or akarah, and then the next word first letter should be ekarah or aikarah. Only when you join akara ekara or akara chai aikara, it will become chai I. adhigam ed. Hmm. Chai adhigam etat. Second word is okay. First word Chai chai. ah Chai I plus a will not give you I. A plus a will give you I, or a plus a will give you I. So now you try. chai chai adhigam Hmm. sorry bagini. No problem. Podai Bhagini. च प्लस एतत् चैतत् Cha plus etat. adhigam So what was happening? Cha madhye the last पूर्वपदम् letter is akara, isn't it? Then you have ekara. So akara plus ekara is giving you aikara. Clear, Usha Bhagini? okay okay bagini astu. Now try the next one. Ekaikam Hmm. ekaikam Hmm. eka eka adhigam akam eka adhikam Hmm. akam ekaikam eka eka adhikam kai become a பகினி கை ஸ்பிளிட் இல்லையா பகினி கையை வந்து தான் நம்ம ஸ்பிளிட் பண்றோம் Yes, yes, yes. கை சோ கா Hmm. ஏக அதிகம் அகம் Akam nasti na. Eka. In that itself you have akaraha. So next one should be what? A or I. So what will it be? ஏக அதிகம் ஏகம் ஏகம் Very good. Eka adhikam அதிகம் ekam. ஏகம் ஓகே ஓகே Now you are getting it? யா பகினி யா Okay, right. Next one. Nainam. का वदति? नैनं का वदति? अस्तु. पद्मा भगिनी वदतु. नैनं न प्लस् येनं न प्लस एनं. सम्यक्. वेरी नैस्. अनन्तरं तवौदार्यं का वदति? अस्तु. गोदै भगिनी एव वदतु. तव प्लस तव अधिकम् औदार्यम् पूर्वपदस्य अन्तिमाक्षरं व इव अधिकम् अ परपदस्य आदि अक्षरम् औ सम्यक्. बहु सम्यक्. तव औदार्यम् धन्यवादः तव सम्यक्. अस्तु. पूर्वस्मिन् वर्गे वयं कर्मणि प्रयोगः कृतवन्तः किल. एकवारं पुनः स्मरणं कुर्मः. अनन्तरम् अन्यविषयाः विषये वयं तत् कुर्मः. अस्तु. अस्तु. वयं दृष्टवन्तः धातोः अकर्मकधातोः सकर्मकधातोः भवति. अकर्मकधातोः इत्युक्ते यत्र कर्म न भवति.
यस्मिन् वाक्ये किं धातोः कर्म न भवति। शिशुः रोदिति इति। रोदिति इत्युक्ते किं रोदिति, एतादृशं वयं प्रश्नं न प्रष्टुं शक्नुमः। अतः शिशुः रोदिति। So you can't say what crying, all these things we can't say, like how it was crying, we can't describe all I mean those things we cannot say. Okay, अतः कर्मपदं न भवति अत्र। तादृशं धातोः अकर्मकधातोः इति वयं कथयामः। अनन्तरं सकर्मकधातुः। सकर्मकधातुः इत्युक्ते यत्र कर्म भवति। सामान्यतया यदा वयं उपयोगं कुर्मः, रामः पाठं पठति। रामः इति कर्तृपदं भवति, पठति इति क्रियापदं भवति। किं पठति वा कं पठति? पाठं पठति। So when you get the answer for that, it becomes a, when you have the karma padam, then it becomes a sakarmaka dhatu. So pathati iti sakarmaka dhatu bhavati, roditi iti akarmaka dhatu bhavati. Vayam etadrisham drishtavantah. कर्तरि प्रयोगः, कर्मणि प्रयोगः, भावे प्रयोगः इति त्रिविधाः प्रयोगाः भवन्ति संस्कृते इति वयं दृष्टवन्तः। कर्तरि प्रयोगः इत्युक्ते यस्मिन् वाक्ये कर्तृप्राधान्यं भवति तद्भवति कर्तरि प्रयोगः। कर्मणि प्रयोगः इत्युक्ते यत्र यस्मिन् वाक्ये कर्मप्राधान्यं भवति तद्भवति कर्मणि प्रयोगः। भावे प्रयोगः इत्युक्ते यत्र क्रियायाः प्राधान्यं भवति तद्भवति भावे प्रयोगः इति। यथा शिशुः रोदिति, अत्र पश्यतु भावे प्रयोगे एतत् वाक्यं भवति। रोदिति इति क्रियापदस्य एव प्राधान्यं भवति अत्र, तादृशम्। अनन्तरं कर्मणि प्रयोगः किं भवति इति वयं दृष्टवन्तः। कर्मणि कर्तरि मध्ये बालकः पाठं पठति। यत्र बालकः इति प्रथमा विभक्त्यां भवति, पाठं द्वितीया, पठति इति क्रियापदं भवति। एतत् पठति इति क्रियापदं कर्तृपदमेव अनुसरति। अतः बालकः प्रथमा मध्ये भवति, अतः एव पठति इति। बालकाः भवन्ति चेत् किं भवति? यत्र पठन्ति इति कर्तृपदम् अनुसरति। कर्मणि प्रयोगे किं भवति? बालकेन पाठः पठ्यते इति। बालकेन इति तृतीया विभक्ति मध्ये आगच्छति। पाठः इति प्रथमा, पठ्यते इति क्रियापदम्। अत्र क्रियापदं कर्मपदमेव अनुसरति। पाठः इति भवति प्रथमा मध्ये, अतः एव पठ्यते इति। किं भवति? बालिकाभिः पाठं पठ्यते इति वयं वक्तुं शक्नुमः। बालिकाभिः इति बहुवचने भवति चेदपि कर्तृपदं बहुवचने चेदपि पठ्यते एव आगच्छति। पठ्यते, why is that so? Because पाठः इति प्रथमा विभक्त्यन्तं भवति, अतः एव पठ्यते। अस्तु वा? So we also saw that this kartari is in the form of 1 to 1. This is just for our understanding so that you don't make a mistake. So 1 to 1, where balakah is prathama vibhakti, that is the kartrupadam is in prathama vibhakti, patham karma padam is in dvitiya vibhakti, and pathati will always be as per the kartrupadam. Okay. Similarly, in karmani, what is happening? In karmani, balakena, the kartrupadam is in tritiya vibhakti. That is why we say 3-1-1. Pathah is in prathama vibhakti, and pathyate, this will also be in prathama, because whatever is the karma padam, it will be
according to the karma padam. Okay, so that is why we learnt this also last class. So we also learnt that how karmani form is obtained. The dhatuhu plus yakaraha plus te, it will give you the karmani padam. So pat dhatuhu bhavati, pat adhikam ya adhikam te pathyate, khad adhikam ya adhikam te khadyate, likh adhikam ya adhikam te likhyate, धाव इति धातु भवति, धाव अधिकं य अधिकं ते धाव्यते, क्रीड अधिकं य अधिकं ते क्रीड्यते. And then we saw this also ekavachane, pathyate pathyete pathyante, pathyase pathyethe pathyatve, pathye pathyavahe pathyamahe. Here we also saw that karmani padam, the karmani kriya padam, okay, these will always be in the atmanepadi form. Okay, so it will always be in the atmanepadi form. That is why it is pathyate. So same thing happens here, pathyate pathyete, like vandate vandate vandete vandyante. So even the atmanepadi dhatuhu will take the same form. वंद भवति चेत वंद अधिकम या अधिकम ते वंद्यते इति भवति. So parasmaipadi, atmanepadi, both will take the atmanepadi roopam only. So pathyate pathyete pathyante, pathyase pathyethe pathyatve, pathye pathyavahe pathyamahe. Okay, till this I suppose everybody is clear. Okay, so today, then next we will get into the anya vishayaha. So you all will start presenting. First sukti, Meera Bhagini vadati va? आं भगिनि. Vadatu. नमस्कारः सर्वेभ्यः. प्रथमपाठ आरम्भे एकः सूक्ति अस्ति. तत् सूक्ति वयम् अद्य पश्यामः. सूक्ति इत्युक्ते सुन्दर उपदेशः, that is beautiful verse. कार्याणां कर्मणा पारं यो गच्छति स बुद्धिमान्. He who achieves his end with effort is indeed wise. यः कर्मणां कार्यं पारं गच्छति सः बुद्धिमान्. यः प्रयत्नेन कार्यं करोति सः बुद्धिमान् इति अर्थः भवति. उदाहरणं भगीरथ प्रयत्नं. भगीरथः गंगा नदी आनेतुं महतीं तपस्यां कृतवान्. तस्य कठिनप्रयत्नं कारणम् आकाशगंगा भूम्यां प्रवहति. एतत् सूक्ति रामायणात् भवति. एषा सूक्ति भगीरथ प्रयत्नं सम्बन्धः अस्ति. भगीरथः इक्ष्वाकु वंशस्य नृपः. रामः अपि belongs to Ishwaka kula. I think तथा रामायणे एषा सूक्ति आगच्छति इति. That's it, भगिनी. अस्तु, धन्यवादः भगिनी. बहु सम्यक् कृतवती, बहु सम्यक्. धन्यवादः. सम्यक् प्रयत्नं.
So here कार्याणां कर्मणापारं यो गच्छति स बुद्धिमान् इति भवति. कार्याणाम् इति षष्ठीविभक्तिमध्ये आगच्छति. अस्तु. कर्मणा इति तृतीया विभक्ति, पारम् इति द्वितीया विभक्तिमध्ये यः प्रथमा गच्छति क्रिया सः स बुद्धिमान् इति प्रथमा विभक्तिमध्ये आगच्छति. अत्र किं वदति? यः परिश्रमेण कार्यं कृत्वा तस्य लक्ष्यं प्राप्नोति सः एव बुद्धिमान् अस्ति इति वदति. अत्र मनोरथैः न, अस्तु, मनोरथैः न, अपि तु परिश्रमेण कार्यं कृत्वा एव सः तस्य लक्ष्यं प्राप्नोति. अहम् एतद् करवाणि, अहम् एतादृशं करिष्यामि इति मुखे वक्तव्यं चेत् किमपि न प्राप्तं भवति किल. प्रयत्नेन एव यः साधयति सः एव बुद्धिमान् अस्ति. प्रवेशस्तरे वयं पठितवन्तः किल, एका सुभाषितं उद्यमेनैव सिद्ध्यन्ति कार्याणि मनोरथैः. उद्यमेनैव सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः इति वयं पठितवन्तः किल. समान अर्थेन एव अस्य सूक्तेः अपि भवति अत्र. सो केनापि मृगाः सिंहस्य मुखे स्वयं प्रविश्य न वदति मां खादतु इति. सिंहमेव परिश्रमेण एव तस्य भोजनं प्राप्नोति. सः परिश्रमेण गत्वा आखेटं कृत्वा एव सः तस्य भोजनं प्राप्नोति एव. तो तादृशम् एव अत्र उक्तवान्, यः परिश्रमेण कार्यं करोति सः एव बुद्धिमान् इति, तस्य लक्ष्यं प्राप्नोति. अस्तु, बहु सम्यक्. अनन्तरं व्यवहारिकशब्दः अस्ति, किन्तु दीप्ति भगिनी न भवति. अस्तु, चाटुश्लोकः का वदति? अहं भगिनि. वदतु भोदे. नमः सर्वेभ्यः. चाटुश्लोकः. एकः पण्डितः आसीत्. तस्य एका पुत्री आसीत्. सा अपि सम्यक् पठितवती. सा विवाहं कर्तुं वरः अपि बुद्धिमान् एव भवनीयम् इति इष्टवती. अतः वरस्य बुद्धिः परिशोधनं कर्तुं सा द्वे प्रश्नं पृष्टवती. तस्य ज्ञानं बहु न्यूनमेव आसीत्, परन्तु सः गर्वेण आगतवान्. सा पृष्टवती, विहस्य विहाय अहं काः विभक्त्यः इति. सः उक्तवान्, विहस्य षष्ठी विहाय चतुर्थी अहं द्वितीया विभक्तिम् आगच्छति इति. किं भगिनि वदामि वा? सा ज्ञातवती सः रामशब्दम् एव ज्ञातवान् इति. अतः तस्याः पितरम् उक्तवती, यस्य षष्ठी चतुर्थी च विहस्य च विहाय च यस्याहं च द्वितीया स्यात् द्वितीया स्यामहं कथम्? वयं जानीमः तस्य उत्तरम् अशुद्धम् एव. अहं प्रथमा विभक्तिम् आगच्छति. विहस्य विहाय नामपदं नास्ति, द्वयोः प्रत्ययः एव, अव्ययम् अपि. तत्र विभक्तिप्रयोगं नास्ति. अतः सा उक्तवती, यस्य ज्ञानं विहस्य विहाय षष्ठी चतुर्थी अहं द्वितीया विभक्तिम् अहं कथं तस्य विवाहं करोमि इति सा पृष्टवती. तस्याः पुत्रं पृष्टवती. धन्यवादः महोदय. अति उत्तमं भगिनी, बहु सम्यक्. धन्यवादः. एनी डाउट्स्? एनीबडी? प्रश्नं भवति चेत् पृच्छतु. एव्रिबडी अंडरस्टूड?
अस्तु अत्र विहस्य विहाय इति अव्ययपदानि भवन्ति विहस्य विहाय ल्यप् प्रयोगं भवति अहम् इति प्रथमाविभक्तिमध्ये आगच्छति सो तदेव बहु सम्यक् धन्यवादः महोदय। अनन्तरं समस्या दीप्ति भगिनी एव किल समस्या नागति अस्तु सुभाषितं विजया भगिनी वदतु सर्वेभ्यः नमस्कारः। सुभाषितं एकनिमिषं सर्वे एकवारं इफ् यू वाण्ट् नोट्स् आर् समथिङ्ग् प्लीज़् डू नोट इट् डौन् ओके and try to make your own meaning for this, try to get your own tatparyam for this. Okay, this is just a try, just listen to this very carefully, very important. Am bhagini vadatu आशाया ये दासास्ते दासा सर्वलोकस्य आशा येषां दासी तेषां दासायते लोकः। मने आशायाः पदविभागः प्रथम पार्ट पदविभागः आशायाः मने those who are of desire दासा अर्थात् कार्यं करोतु प्रथमं पदविभागं करोतु अनन्तरं प्रतिपदार्थं वदतु अस्तु प्रथमं पदविभागः एव करोतु पदविभागः इत्युक्ते the sloka is given you have to split it into separate words okay so that is what Bhagini is doing now आशायाः ते दासास्ते विसर्ग सकारः दासाः ते पदविभागः दासाः सर्वलोकस्य दासा सर्वलोकस्य पदविभाग प्रयत्नं परिवर्तनमे दासाः सर्वलोकस्य द्वितीय पदः आशा येषां दासी तेषां दासायते लोकः is it that is in separate words only is ई पद में वाक्य विश्लेषणं क्रियापदं किं क्रियापदं अद्याहृतम we are choosing it as अद्याहृतं क्रियापदं भवति का भवति दासाः भवन्ति कस्य दासाः सर्वलोकस्य दासाः भवन्ति कासां दासाः आशायाः दासाः भवन्ति entire world इत्युक्ते केचन जनाः सर्वदा अतृप्ताः भवन्ति एतत् अपेक्षितं तद् आवश्यकम् इति चिन्तयन्ति आशायाः दासाः सर्वलोकस्य एव दासाः भवन्ति days of desire are slaves even Tamil song they in that on Rajini song is there like கையில் கொஞ்சம் காசு இருந்து அதற்கு நீதான் எஜமானன் கழுத்து வரை காசு இருந்தால் become your that is எஜமான் so that will rule you so that only even in is there அதுக்கு மிஞ்சினால் அமிர்தமும் நஞ்சம் like that like those who are even Buddha says that asha that those who are in desire is the cause for whatever the sins that is you'll be cling to the
word, that is what they can say, ஆசையே துன்பத்திற்கு காரணம், they used to say. So but in case those who have no desire have the whole world under their control, so that only they used to say that. Like in this second line, kriyapadam is bhavati, kaha bhavati, dasaha bhavati, kesam दासी भवति, ये आशा त्यक्त्वा जीवनं चरति, ते सर्वं प्रपञ्चं तादृशमेव दासः इव आचरति. That is, those who have no desire have the whole world under their control. ये जनाः आकाङ्क्षया दासाः, ते जनाः सकललोकस्य दासाः भवन्ति. आकाङ्क्षा येषां जनानां वशे तिष्ठति, सर्वं प्रपञ्चं तेषां जनानां दासः इव आचरति. Is that fine? Bahu samyak bhagini, bahu samyak. Very detailed one you get. The second one, shall I continue or? No, just a moment. Let's see if anybody is having a doubt over here. So atra, everybody understood? Very nice. Very nicely said, Vijaya Bhagini. So ye ichhayaha sevakaha bhavanti, te सर्व प्रपंचस्य सेवकाः एव भवन्ति किल, किन्तु ये कामः येषां सेवकः भवति, लोकः वा प्रपञ्चः तेषां सेवामेव करोति इति अर्थः भवति अत्र. So very nice Bhagini. We'll go to the next one. Shall I continue? वदतु. साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः, तीर्थं फलति कालेन सद्यः साधु समागमः. Sadhunam, that is those who are pious men. Darshanam, punyam. If you are going to see those sadhu persons, you will get punyam. तीर्थभूताहि, ये साधूनां तीर्थभूताहि समानं है साधवः, तीर्थभूताहि साधवः. दर्शनं पदविभाग, साधूनां दर्शनं पुण्यं तीर्थभूताः हि साधवः, तीर्थं फलति कालेन सद्यः at present तत्क्षणे साधु समागमः. That is, the person, the people on pilgrimage, the visit for pilgrimage center, perhaps a meritorious, the meeting meritorious as visiting pilgrim centers. Perhaps even more, because of the fruit of visiting holy places is got after a long time, maybe in the next birth also. But the very sight of pious men cleanses men of all sins and brings merit at once. That is what what you can say. Subhashitam. Which results, that is, instantly we will get the fruit if you meet the noble persons. That is, Satpurushanam darshanam punyadayakam bhavati. Satpurushaha तीर्थस्वरूपाः, यतः तीर्थं सङ्गः तत्क्षणे फलति. सत्पुरुषाणां दर्शनं पुण्यदायकं भवति. बहु सम्यक् विजया भगिनी, बहु सम्यक्. धन्यवादः. Understood everyone? किम् अत्र भवति इति. So when you meet good people, okay, so when we go to this kshetrams, pilgrimage and all, you get the punyam. Okay, when
after some time, isn't it? Maybe after some time or later on only you are going to get the punyam. But when you are with the spiritual people, holy people, or wise people, or good people, so that punyam will instantly come to you, isn't it? That is what they are saying here. So more than going to the holy place, so like when we say no, when you are with the satsang, okay, so what happens that phalam instantly comes to you. That is what they are saying here. Astu. Bahu samyak. So here what is happening? Yaha manushah sadhum darshanam karoti saha punyam prapnoti. Um, तीर्थस्थलं समानमेव तस्य दर्शनं भवति. तत्कारणेन एव किं भवति, सः पुण्यं प्राप्नोति. यदि वयं साधुजनानां दर्शनं कुर्मः चेत् तस्य पुण्यं तत्क्षणे एव वयं प्राप्नुवन्तः किल. किन्तु तीर्थस्थलं यदि वयं गच्छामः चेत् किं भवति, तत्र कालक्रमेण एव वयं तीर्थस्थलस्य अनुग्रहं वा तत् फलं वयं प्राप्नुमः. ओके, सो दैट इज व्हाट इट इज. सो अद्य तु दीप्ति भगिनी अपि न आगच्छति. अनन्तरं का काव्यकथा करोति, सा अपि न आगच्छति. अस्तु, वयं समापयामः अद्य वर्गः. November 4th will be our next class. अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. हरिः ओम. श्री गुरुभ्यो नमः. हरिः ओम. हरि ओम तत्सत्.